द्वादशोऽध्यायः भक्तियोगः अर्जुन उवाच एवं सततयुक्ताये भक्तास्त्वाम्बर्युपासते ये चाप्यक्षरमव्यक्तं तेषां केयोगवित्तमाः श्रीभगवानुवाच मय्याभीष्यमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेत स्ते मे युक्तमदामताः ये त्वक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र कमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियमेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहितेरताः क्लेशोऽधिकरतस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्योनेव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागराद् भवामि निजिरात् पार्थ मय्यादेशितचेतसां मयि मनादस्व मयि बुद्धिं निवेशया निवशीयसि मय्येव अतोर्धं न संशयः अद चित्तं समादातुं न कश्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिश्चाप्तुं धनञ्जया अभ्यासेऽपि समर्थोऽसि मत्कर्म परमो भव मदर्धमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अतीतदप्यशक्त्योऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुर्यदात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्याग त्यागाञ्चान्ति निरन्तरम् अत्वेष्टा सर्वभूतानां मैत्रकरुण एव च निर्ममोहनिरङ्कार समदुःखसुखर्षमे सन्दुःसततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनोबुद्धिर्यो मद्भक्तसमे प्रियः यस्मान्वीच ते लोको लोकानोदिचेतयः हर्षामर्षमदत्वैकल् मुक्तो यस्स च मे प्रियः अनपेक्षुदृदक्षा उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मत्पक्तसमे प्रियः यो नष्णद्विष्टे नशोंचति न कांक्षति शुभाशुभपरित्यागी भक्तिमान्यः समे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णस्सुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दासुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेन स्थिरमत् भक्तिमान्यप्रियो नरः ये तु धर्म्यादमृतमिदं यतोक्तं पर्युपासते श्रद्धधानामत्परमां भक्तास्तीतीव मे प्रियाः ॐ तत्सदत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः।